ओंकारोबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थस्कंध अथ 30 प्रचेतामानकु विष्णु भगवान को वरदान। नारायण नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमो कल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुका। विदुरोवाच जे त्वयाभिहिता ब्रह्मन् सुताः प्राचीनवर्ष ते रुद्रगीतेन हरिं सिद्धिम् आपु प्रतोष्यकाम्। किं बारस्पतेः परत्रवाथ कैवल्यनाथ प्रियपार्श्ववर्तिन आसाद्य देवं गिरिशं जदृच्छया प्रापुः परं नूनमथं प्रचेतसः। मैत्रेय उवाच प्रचेतो सन्तरु दधौ पितुरादेशकारिणः जपयज्ञेन तपसा पुरञ्जनमतोऽसन्। 10 वर्षसहस्रान्ते पुरुषस्तु सनातनः तेषाम् आविर्भूत्कृष्णं शान्तेन समयनरुचा। सुपर्णस्कन्धमारूढो मेरुशृङ्गं विवाम्बुध पीतवासा मणिग्रीवः कुर्वन् भीतिमिराजिषः। काशिष्णुना कनकवर्णविभूषणेन भ्राजत्कपोलवदनो विलसत्किरीटः। अष्टायुधैर्नुचरैः मुनिभिः सुरेन्द्रैः रासेवितो गरुडकिन्नरगीतकीर्तिः। पीनायताष्टभुजमण्डलमध्यलक्ष्म्या स्पर्धश्रिया परिवृतो वनमालयाद्य। बर्हिस्मत पुरुष आह सुतान् प्रपन्नान् पर्जन्यनादरतया सघृणावलोकः।
श्रीभगवानुवाच वरं गृणीध्वं भद्रं वो जुह्यं मे नृपनन्दन सौहार्देन पृथक् धर्म स्तुष्टोऽहं सौहृदेन वा जो अनुस्मरन्ति सन्ध्यायां जुष्माननुदिनं नर तस्य भ्रातृस्यात्मसाम्यं तथा भूतेषु सौहृदम् जे तु मां रुद्रगीतेन सायं प्रातः समाहिता स्तुवन्तु ह्य कामवरान् दास्ये प्रज्ञां प्रशोभनाम् जज्जुह्यं पितुरादेशम् अग्रहिष्टमुदान्विता अथो वसति कीर्तिर्लोकाननुभविष्यति भविता विस्मृतः पुत्रो नवमो ब्रह्मणो गुणे जयेतम् आत्मवीर्येण त्रिलोकीं पुरयिष्यति कण्डोः प्रम्लोचया लब्धा कन्या कमललोचना तां चापविद्यां जगृहुरुहा नृपनन्दना क्षुत्कामाया मुखे राजा सोमः पीयूषवर्षिणीं देशिनीं रोदमानाय निदधेश दयान्वितः प्रजा विसर्ग आदिष्टा पित्रा मामनुवर्तता तत्र कन्याम्बरारोहां तामुद्वहतमाचिरम् अपृद्गथ धर्मशिलानां सर्वेषां वः सुमध्यमा अपृद्दग्धं धर्मशीलेयं भूयात्पत्रर्पिताशया दिव्यवर्षसहस्राणां सहस्रं महतौजसः भौमान् भोक्ष्यतो भोगान् वैदिव्यांश्चानुग्रहान्मन् अथ मयन्नपायिन्या भक्त्या पक्वगुणाशया उपजास्य समद्धाम निर्विद्य निरयादतः गृह्येष्वा विशतां चापि पुंसां कुशलकर्मणां मद्वार्ता जातजामानां न बन्धाय गृहामता नव्यभद्रोदये यज्ञो ब्रह्मैर्तद्ब्रह्मवादिभिः न मुह्यन्ति न सत्यन्ति न हृष्यन्ति यतो गता मैत्रेय उवाच एवं ब्रुवाणं पुरुषार्थभाजनं जनार्दनं प्राञ्जलयः प्रचेतस तदर्शनध्वस्तमोरजो मुळा गिरा गृणन् गद्गदया सूरोत्तमम् प्रचेतसौचुः नमो नमः क्लेशविनाशनाय निरूपितोदारगुणाह्वयाय मनोवचो वेगपुरोजवाय सर्वाख्यमार्गैर्गतधन्वे नमः शुद्धाय शान्ताय नमः सुनिष्ठया मनस्य पार्थं बिडसद्वयाय नमो जगत्स्थानलयोदयोषु गृहीतमाया गुणविग्रहाय नमो विशुद्धसत्ताय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसत्त्वताम् नमः कमलनाभाय नमः कमलमालिने नमः कमलपादाय नमस्ते कमलेक्षण नमः कमलकिञ्जल्कपिशृङ्गामलवाससे सर्वभूतनिवासाय नमो जुग्मख्यै साक्षिणे रूपं भगवता त्वेतत् एष शेषक्लेशसङ्ख्ययम् आविष्कृतं नः क्लिष्टानां किमन्यत् अनुकम्पितम् एतावत्त्वं हि विभुभिर्भाव्यं दीनेषु वत्सलै यदनुस्मर्यते काले सौविद्या भद्ररन्धनम् येनोपशान्तिर्भूतानां ख्युल्लाकानामपि हताम् अन्तर्हितोऽन्तर्हृदये कस्मान्नो वेदनाशिषः असावेव वरोऽस्माकम् ईप्सितो जगतः पते प्रसन्नो भगवान् येषाम् अपवर्ग गुरुं गति वरं वृणीमहेथापि नाथ त्वत्परतः परात् न ह्यन्तस्त्वद्विभूतीनां सो अनन्त इति गीयसे
पारिजातेऽञ्जसा लब्धे सारङ्गोऽन्यन्न सेवते त्वद्घ्निं मूलमासाद्य साक्षात् किं वृणीमयि यावत्ते मायया स्पृष्टा भ्रमामो यः कर्मभिः तावत् भगवत्प्रसङ्गानां सङ्गः सन्नो भवे तुलयामो लभेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिष यत्रेत्यन्ते कथामृष्टा तृष्णाया प्रसमोजत निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन यत्र नारायण साक्षात् भगवान्नाशिनां गतिः संस्तूयते सत्कथासु मुक्तसङ्गैः पुनः तेषां विचरतां पद्भ्यां तीर्थानां पावनेच्छया भीतस्य किं न रोचेत तावकानां समागमः वयं तु साक्षात् भगवन् भवस्य प्रियस्य सख्यो क्षणसङ्गमेन सुदुःचिकित्सन् सम्यभवस्य मृत्यो विषक्तमं द्वात्यं गतिं गतास्म जन्नः स्वधीतं गुरवः प्रसादिता विप्राश्च वृद्धाश्च सदानुवृत्त्या आर्या नतः सुहृदभ्रातरश्च सर्वाणि भूतान्य न सूययैव जन्नः सुतप्तं तपयेतदीश निरन्धसां कालं वद ब्रह्मवप्सु सर्वं तदेतत्पुरुषस्य भुम्नो वृणीमहे ते परितोषणाय मनो स्वयंभूर्भगवान् भवश्च ये अन्ये तपो ज्ञानो विशुद्धसत्त्वा अदृष्टपारा अपि जन्महीम्नः स्तुवन्त्यथोक्त्या तत्समं गृणीम नमः समाय शुद्धाय पुरुषाय पराय च वासुदेवाय सत्त्वाय तुभ्यं भगवते नमः मैत्रेय उवाच इति प्रचेतोभिरभिष्णुतो हरिः प्रीतश्चेतताः शरणवत्सल अनिच्छतां जान् अतृप्तचक्षुषां जजोस्वधामान अपवर्गबीर्यः अथ निर्जाय सलिलात् प्रचेतस उदन्वत भिक्षाकूप्यन्द्रुमैश्चन्नां गां रोधुम् इब्रोच्छितैः ततोऽग्निमारुतौ राजन्न मुञ्चन् मुखतो रुषा महिं निर्विरुद्धं कर्तुं संवर्तकैवात्यये भस्मस्यात् क्रियमाणां स्तान् द्रुमान् वीक्ष्य पितामह आगतः समयामास पुत्रान् बर्हि स्मृतो न हि तत्रावशिष्टा जे वृक्षा भीता दुहितरं तदा उच्छ्रुस्ते प्रचेतुभ्यो उपदिष्टा स्वयंभुवा ते च ब्रह्मणो आदेशान् मारिषामुपजेमिरे यस्यां महद् अवज्ञानात् अजनन्यजनजो निजः चाक्षुषे त्वन्तरे प्राप्ते प्राक्सर्गे कालविद्रुते यः ससर्ज प्रजायिष्टा स दक्षो दैवचोदितः जो जायमानः सर्वेषां तेजस्तेजस्विनां ऋचा स्वयोपादत्तदाख्याच्च कर्मणां दक्षमब्रुवन् तं प्रजासर्गरक्षायाम् अनादिरभिशिष्य च जुजोच जुजुजेनांश्च स वै सर्वप्रजापतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 300 भीमस्यापि रणे भङ्गो मुनेः अपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न भिद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।